इन शब्दों के साथ मैं अभिजीत पंडित जी का स्वागत करता हूं। 10 निमेष केवल प्रेजेंटेशन करते हैं। 10 minutes for presentation and 2 minutes for discussion. अभिजीत पंडित जी। ओम मंगलाचरणेन प्रारंभं करोमि। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। नमस्सर्वेभ्यः। इदं मम प्रथम सम्मेलनम् अस्ति। मासत्रयं पूर्व एव अहं MA कोर्स संपूर्णं कृतवान् अस्ति। तथा मम संभाषणकौशल्य एवं तावत् सम्यक् नास्ति। अतः यदि मम भाषणे काचित् त्रुटयः भवति चेत् क्षम्यताम्। एतत् सम्मेलनस्य विषयः अस्ति प्रिवेन्शन मैनेजमेंट resolution of conflicts in Vedic tradition. तदनुसारं इदं शोधपत्रं मनुष्याणां जीवने विप्रतिपत्तीनाम् अथवा संघर्षाणां विषये अस्ति। यदि संघर्षः द्विविधः वर्तते। बाह्यसंघर्षः आन्तरिकसंघर्षः एव। केचन संघर्षाः भौतिकाः वा बाह्यजगति अवलोकिताः सन्ति। केचन मनुष्याणां मनसः अन्तर्जायमानाः सन्ति च। यदि वयं समुद्रे पश्यामः तर्हि उपरि यद् दृश्यते तत् अधः घटनास्य क्रियाकलापस्य परिणामः एव। तथैव यदा अहं समुद्रे यदि क्षोभाः भवन्ति तदा वयं जलस्य उपरितले विशालान् तरङ्गान् अपि द्रष्टुं शक्नुमः। तथैव मनुष्याणाम् अन्तः अपि यदि वयं पश्यामः बहिः दृश्यमानानां विग्रहाणां मूलं मनुष्याणां मनसः अन्त एव भवति। इदमेव अस्य शोधपत्रस्य मुख्यविषयः अस्ति। यदा अन्तः तथा बहिः। कथम एते आन्तरिकसंघर्षाः मानवानां बाह्यव्यवहारं प्रभावयन्ति। अहम् एतदर्थं महाभारतस्य केषाञ्चित् पात्राणाम् अन्वेषणं कर्तुं प्रयत्नं कृतवान् अस्मि। जनाः महाभारत इति काव्यं यदि वयं पश्यामः, जनाः प्रायशः युद्धस्य इतिहासरूपेण जानन्ति। तत्र बालकालात् आरभ्य कौरवपाण्डवयोः अनेकाः घटनाः वर्णिताः सन्ति। तेषां नानापूर्वजानां रमणीयाः कथाः अपि तत्र वर्णिताः सन्ति। किन्तु यदि वयं सूक्ष्मतया पश्यामः चेत् वयं द्रष्टुं शक्नुमः यत् अस्य महाकाव्यस्य प्रत्येकपात्रं स्वस्य मनसि अपि बृहत्तरं संग्रामं सम्मुखीकरोति। अतः अहम् अन्वेषणम् अत्र करोमि। तेन कान् संघर्षान् अनुभूतवन्तः, एतान् संघर्षान् कश्चन समाधानं प्राप्नुवन्ति वा, किम् एतत् समाधानं, तेभ्यः काचित् बाह्यसहायता उपदेशो वा प्राप्तः वा इत्यादि विषयाः एते शोधपत्रे चर्चिताः सन्ति। एतानि 7 पात्राणि अहम् अन्वेष्टुं प्रयत्नं कृतवान् अस्ति। अधुना वयं तेषां केषाञ्चित् उदाहरणानि पश्यामः। प्रथमः
वयं धृतराष्ट्रस्य सङ्घर्षः पश्यामः। जन्मना अन्धत्वात् सः सहानुभूतिपूर्णं स्थानं लभते धृतराष्ट्रः। तथापि सः केवलं शरीरनेत्रैः अन्धः न प्रतिभाति। स्वपुत्रं दुर्योधनं प्रति अन्धप्रेम्णा कारणेन तस्य आन्तरिकसङ्घर्षः अधिकं दयनीयं प्रतिभाति। हस्तिनापुरस्य शासकरूपेण स्वभ्रात्रा तु पाण्डोः पुत्राणामपि तस्य कर्तव्यं दायित्वं च आसीत्। किन्तु यदा पाण्डवेभ्यः तेषां न्यायं दातव्यम् आसीत् तदा धृतराष्ट्रः सदैव सङ्घर्षमाणः प्रतिभाति। पुनः एते सङ्घर्षे सः एकाकी नास्ति। तस्य अत्यन्तसमर्थः बुद्धिमान् च भ्राता विदुरः प्रत्येक अवसरे तस्य मार्गदर्शनं करोति। विदुरस्य इदम् एकम् उदाहरणमस्ति। सा सभा यत्र न सन्ति वृद्धा न ते वृद्धा ये न वदन्ति धर्मं नासौ धर्मो यत्र न सत्यमस्ति न तत् सत्यं यत् छलेन अन्वविद्धम् इति इदम् एकम् उदाहरणं। किन्तु विदुरस्य धृतराष्ट्राय उपदेशेन महाभारते बहूनि अध्यायानि पूरितानि सन्ति। सः अग्रजं प्रति आदरेण च व्याख्यायते इति भाति। किन्तु यद्यपि विदुरः एतादृशरीत्या सः अग्रजं उपदेशयति, सः स्वमनसि विद्यमानं सङ्घर्षम् अतिक्रमितुं न शक्नोति। यदि धृतराष्ट्रः स्वपुत्रं प्रति अन्धप्रेमम् अतिक्रम्य स्वस्य आन्तरिकसङ्घर्षम् अतिक्रमितुम् अशक्ष्यत तर्हि कदाचित् महाभारते तस्य अन्तिमयुद्धं प्रति कश्चन अधिकशान्तिपूर्णं समाधानं प्राप्तुम् अशक्ष्यते इति एकः विचारः अस्ति। तथैव अग्रिम उदाहरणमस्ति अर्जुनस्य। अर्जुनः तु विश्वस्य श्रेष्ठः धनुर्धरः, महान् योद्धा च, यं वारं वारं युद्धेषु विजयं प्राप्तवान्। किन्तु यदा सः द्वयोः सेनयोः मध्ये स्थितः आसीत् तत्र महान् भौतिकयुद्धः आरब्धुम् उद्यतः आसीत्। पाण्डवानां कौरवाणां च मध्ये युद्धं बाह्यसङ्घर्षस्य उदाहरणम् अस्ति। किन्तु एतत् प्रसङ्गे अर्जुनस्य मनसि तु महान् सङ्घर्षः प्रचलन् आसीत्। अहं स्वमित्रान् स्वजनान् कथं हन्तुं शक्नोमि? अहम् एतादृशं रक्तपातं कृत्वा सुखी भविष्यामि वा? ततः कृष्णः तस्मै दिव्यमार्गदर्शनं करोति। सः पृच्छति, स्वजनं हि कथं हत्वा सुखिनः स्याम? भगवद्गीता उपदेशपश्चात् अर्जुनस्य आन्तरिकसङ्घर्षः समाधानं प्राप्नोति। सः आत्मविश्वासेन सह बाह्यसङ्घर्षः इत्युक्ते भौतिकयुद्धं सम्मुखीकर्तुं सज्जः भवति तथा धर्मस्य विजयं सुनिश्चितं करोति च। So these are two examples that we are talking today. आन्तरिकसङ्घर्षस्य समाधानं कथं बाह्यसङ्घर्षाणां समाधानं प्रति नयति इत्यस्य एतत् उत्कृष्टम् उदाहरणमस्ति अर्जुनस्य। धृतराष्ट्रः अपि आन्तरिकसङ्घर्षम् अनुभूतवान्, किन्तु सः तं सङ्घर्षम् अतिक्रमितुं न अशक्नोत्।
यदि यदि सः स्वमनसि दृढं निश्चितवान् अभविष्यत् कदाचित् सः युद्धस्य घटनां निवारयितुम् अशक्ष्यत् इति इति एकः दिस् इस् वन् आफ् द कन्क्लूजन्स् ऐ हेव् सॉरी अन्यापि भीष्म कुन्ती कर्णादि उदाहरणानि एतादृशरीत्या एव एते शोधपत्रे चर्चितानि सन्ति। अत्र यदा वयं महाभारतकाले उद्भूतान् संघर्षान् अध्ययामः अद्यतनसंघर्षैः तुलयामः च तदा केचन सामान्यांशाः दृश्यन्ते। यदा when we discussed the previous sessions as well, संघर्षाः बहूनि सन्ति इति दृश्यते। तर्हि यथा एकं बीजं वृक्षम् उत्पादयति, वृक्षाः च सामूहिकरूपेण वनं जनयन्ति, तथा समाजे अपि एतत् सत्यम्। यथा पर्याप्तजलसिञ्चनेन वृक्षसंवर्धनेन च वयं मरुभूमिम् अपि वर्षावने परिवर्तितुं शक्नुमः, तथैव अस्माकं मनांसि अपि परिणमयितुं शक्यन्ते। मनसः एतादृशं परिवर्तनं व्यक्तिगतचित्तस्य शान्तिं जनयति। तथैव यदा एकैका व्यक्तिः एतादृशम् आन्तरिकपरिवर्तनम् अनुभवति, सम्पूर्णजगति अपि सा शान्तिः अनुभूयते। अर्थात् आन्तरिकसङ्घर्षाणाम् उत्पत्तेः कारणानि अपि अत्र लिखिता अस्ति। समुचितमार्गदर्शनस्य अभावः, अपूर्ण अभिलाषा, अनुचिता अपेक्षा इति। तर्हि मनसः आन्तरिककलहस्य वशात् बाह्यविप्रतिपत्तीनाम् अपि नाशः भवितुम् अर्हति इति मुख्यसन्देशः अस्ति इत्यस्य शोधपत्रे। धन्यवादः। Sorry for any